अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मवित् श्रीभगवानुवाच अक्षरं परमं परमं स्वभावोद्यन्तमुच्यते भूतभावोद्भवो विसर्ग कर्मसंहिता अधिभूतं खरो भाव पुरुषाश्चादिदैवतम् अधियज्ञे अहमेवत्र देहे देहोऽपिताङ्गर अन्तकाले च मामेव स्मरणमुक्ता कलेवरं ज प्रयाति समद्भावं जाति नास्तत्र संशय जं जं वापि शरणभावं तजत्तन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावित तस्मात् सर्वेषु कालेषु मामनुस्मर युद्ध च मर्यार्पित मनोबुद्धि मामेवैश्यस्य संशयम्